Nandi's ears as well, something that could very well be possible or be seen here as well. So this is something that is possible, and perhaps the Prime Minister could be seen doing a bit later as well. But as कल्याण विद्यामिनाय नित्यं काञ्चस्वस्तिं ब्रुवन्तु नः जतो जातः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः असुभ्यः सुशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां गंगापाणिं च भैरवं वन्दे काशीमुहागंगां भवानीं मणिकर्णिकां वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वतीं संज्ञातौ सर्वकामार्थसिद्धये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। संकल्पः पुष्पद्रव्यं चादाय संकल्पः ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य श्रीब्रह्मणोन्नी द्वितीये परार्धे विष्णुपदे श्रीश्वेतवाराहकल्पे जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तैकदेशान्तर्गते अविमुक्त वाराणसी क्षेत्रे आनंदवने महाश्मशाने गौरी मुखे त्रिकंटक विराजिते असि वरुणयोर्मध्ये भागीरथ्याः पश्चिम दिग्भागे विक्रमशके बौद्धावतारे वर्षेऽस्मिन् आनन्दनाम्नि संवत्सरे श्रीसूर्ये दक्षिणायने हेमन्तऋतौ महामाङ्गल्यप्रदमासोत्तमे पुण्यपवित्रे शुभे मार्गशीर्ष मासे शुक्ले पक्षे दशम्यां शुभ पुण्यतिथौ चंद्रवासरान्वितायां गोत्रः नामधेयो गुणे आत्मनः श्रुति स्मृति पुराणो वेदोक्त शास्त्रोक्त फल प्राप्त्यर्थम श्री विश्वेश्वर सांब सदाशिव कृपा प्रसाद द्वारा देशेऽस्मिन् सुख शांति सौमनस्याभिवृद्ध्यर्थम भारतीयानां धर्म बुद्धि लाभार्थम समस्त संसारस्य प्राणिनां कल्याणार्थम कायिक वाचिक मानसिक सांसर्गिक पातक ज्ञाताज्ञात दुरित क्षय द्वारा धर्मार्थ काम मोक्ष पुरुषार्थ चतुष्टय सिद्ध्यर्थम श्री विश्वेश्वर सांब सदाशिव
सुप्रसन्नार्थम विशेषतः श्री काशी विश्वनाथ धाम लोकार्पण अवसरे अद्य यथाविधि भगवता श्री विश्वेश्वरस्य सांब सदाशिवस्य यथोपचारैः पूजनं करिष्ये। तत्रादौ निर्विघ्नता परिसमाप्त्यर्थं महागणपति स्मरणं च करिष्ये। लंबोदरं परमसुन्दरमेकदन्तं पीताम्बरं त्रिनयनं परमं पवित्रं मुद्गद्दिवाकरदिवोज्ज्वलकान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भूरिमुक्तिहेतु गणेशाम्बिकाभ्यां नमः। ध्यायेन् नित्यं महेशं रजतगिरिं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगमराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्फुटममरगणैर्व्याघ्रकृत्यं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रमो नमस्ते रुद्रमन्यवौतोदैकवे नमः। बाहुभ्यामुदते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी दयान सर्वा सन्तमया गिरिसन्ताभिजाकसे। ध्यानार्थे रत्नसिंहासनार्थे बिल्वपत्रं समर्पयामि। ओं जामि भुङ्गिरिशन्तहस्ते विभगतवे शिवाङ्गिरिप्रदां कुरु माहि पुंसे। पुरुषं जगत शिवेन वचसा त्वा गिरिसाक्षात् वदामसि यथा नः। सर्वविजगदयत्मकुसुमना अजगोचदधिपता प्रथमो दैव्यो विगग अहिंज सर्वाञ्जं भयं सर्वाच्च जातु धान्यो धराचिः पराशुभ असौ जस्ताम्रो अरुणौ तव बृहु सुमङ्गलः। देचैनगो रुद्र अभितो दिशुषिताः सहस्रसो वैधाकुहेडयि। एतानि पाद्यार्घ्यात्मनि हस्तानि अपुरात्मनि अर्घ्यं समर्पयामि। पयः पृथिव्यां पयो गणेकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतेः प्रदिशः सन्तु मयम्। श्री विश्वेश्वर सांब सदाशिवाय नमः। पयस्तानं समर्पयामि। पयस्तानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आत्मनीयं जलं समर्पयामि। ओं दधिग्रावणो अर्कारिघञ्जिग्नो रसस्य वाजिनः सुरभिनो मुखाकर्णप्रण आयुर्गुङ्गिवारि गदा। श्री काशी विश्वेश्वर सांब सदाशिवाय नमः। दधिग्रावणं समर्पयामि। ओं घृतं मिमिक्षे घृतमस्य यो निर्घृते घृतं वस्य धाम अनुपधमा वहमादय स्वस्वाहा। घृतं घृतवक्षिहव्यं मधुपातारिताय ते मधुक्षरन्ति सिन्धवः। माध्वीर्णः सन्तोखली मधुनतमुतो फसो मधुमत्पार्थिवधूरजः। मधुजौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमाम् अस्तु सूर्यः। माध्वीर्गावो भवन्तु नः अपागुरसमुद्भयसकु सूर्ये सन्तगु समाहितम्। अपागुरसस्य यो रसस्तम्भो गृणामुत्तममुपयाम गृहीतो सीन्द्राय स्वाजुष्टं गृणां मेघतेजो निरेन्द्राय स्वाजुष्टतमं मामित्यन्धनुः कपतिनो विशल्यो बाणवाङ्कुत अनेशन्नस्य या इघव आपुरस्य विगङ्गते। अग्मुसुनाते अग्मुसुः पृच्छतां परुखा परुः गन्धते सोमभवतु मदाय रसो अच्युतः। श्री काशी विश्वेश्वर सांब सदाशिवाय नमः। पयस्नानं दभिस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं पञ्चामृतस्नानं फलोदकस्नानं गन्धोदकस्नानं च समर्पयामि। ओं शुद्धावाला सर्वशुद्धावालो माणिवालस्त आश्विनाः श्वेताः श्वेताक्षो ऋणश्रे
सदाशिवाय नमः शतोदकस्नानं समर्पयामि गंगे च जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यताम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनान् दितो मुक्षीयमामुता गन्धद्वारां दुराधरसां नित्यपुष्टां करीं ईश्वरीं सर्वभूतानां दामिहोपये स्त्रियम् असौ यो वसपति नीलग्रीवो विलोहिता उभैनं गोपा अदृशन्नुदार्जो मृडयातिनः श्रीकाशी विश्वेश्वर साम्ब सदाशिवाय नमः वस्त्रं यज्ञोपवीतं च समर्पयामि प्रामुं च धन्वादस्वमुवायो राज्योर्जाम्माजाश्चते हस्तैकवः पराता भगवो पपाक्वां गन्धर्वा अखनस्त्वामिन्द्रस्त्वा बृहस्पते त्वामोघधे सोमो राजा विद्वां चक्षुमाधमुच्यता श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं लेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यतां कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे परमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपत्रे हरिवेष्टितो विजयते गोपालचूडामणे व्यायुधं जमनगे कस्यपस्यत्रायुधं माजदेवे पुत्रायुधं तान्नो अस्तुर्यायुधं श्रीसाम्ब सदाशिवाय काशी विश्वेश्वराय नमः अस्मान् लेपनं समर्पयामि प्रियायश्च मे नवाश्च मे माखाश्च मे तिलाश्च मे मुगाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे असूराश्च मे जतेन गमन्तां विध्यन्धनुः कपर्दिनो विशल्यो माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रगृह्यताम् श्रीकाशी विश्वेश्वर साम्ब सदाशिवाय नमः नानाविध पुष्पमालाः समर्पयामि मन्दारमालां गुलगालगालैः कपालमालां चितशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय साम्ब सदाशिवाय नमः नानाविध पुष्पमालाः समर्पयामि यैरिव भोगैः पर्येति बाहुन्द्याय हेतिं परिवादमानः हस्तगनो विश्वा वायुनाभिर्विद्वा पुंसं परिपातु विश्वातः नैवेद्यं पुरः संस्थाप्य ॐ अग्निर्देवता पातु देवता सूर्यो देवता चन्द्रमा देवता भगवो देवता रुद्रा देवता दिव्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता
भवं भवानी सहितं नमामि कदलीगर्भसम्भूतं कर्पूरं तु प्रदीपितम् आराध्यमहं कुर्वे पश्यमे वरदो भव चन्द्रभस्ममङ्गलनीराजनं समर्पयामि जलेन शीतलीकरणम् पुष्पैरेवाभिवन्दनम् हस्ताभ्याम् आत्मवन्दनम् हारार्थिक्यग्रहणम् हस्तप्रक्षालनम् मन्त्रपुष्पाञ्जलिः करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परागं वीरमवेतं वा सर्वमेतच्छमस्व जय जय करुणाते श्रीमहादेव शम्भो सानन्दमानन्दवने सनन्दम् आनन्दकन्दं हरपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये गङ्गातरङ्गरमणीयजलाकलापम् गौरी निरन्तरविभो श्रुतवामभागम् नारायण प्रियमनङ्गमनापारम् वाराणसी पुरवती भगवेश्वनाथम् तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेवा तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सप्तजन्मकृतं पापं स्वर्णेन विनश्यति काशी विश्वेश्वर साम्ब सदा शिवाय नमः शरणकमलेषु मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि अनेन कृतार्चनेन देशकालादि अनुसारतः यथा ज्ञानेन विहितेन पूजनाख्येन कर्मणा तेन श्रीकाशी विश्वेश्वर साम्ब सदा शिवादि देवता सांगा सपरिवारा सायुधा सशक्तिका सवाहना सगणा प्रियंतां नमः श्रीकाशी विश्वेश्वरार्पणमस्तु नमः सर्वैकार्थाय जगदाधार हेतवे साष्टाङ्गोऽयं प्रणामस्ते प्रणयेन मया कृतः पापोऽहं पापकर्माहं पापात्मा The Prime Minister right now participating in the puja at the Kashi Vishwanath temple. Yesterday when we were there, we were talking to the head priest of the Kashi Vishwanath temple, and he told us that 7 seers would be taking part in different aspects of conducting the entire ritual, the entire arti, the entire puja of the Kashi Vishwanath temple. The Prime Minister is taking part there. He came in with the kalash which had the waters of the river Ganga, of Ganga water, and he offered it at the Kashi Vishwanath temple. He is going to be making a small offering as well, is what the temples tell us. And you can see him put a small coin which he had in his pocket, is what we were told that he would be doing. After this, the Prime Minister would be going on and inaugurating the Kashi Vishwanath corridor. It's been his dream. It's been something that he promised the people of Varanasi in the year 2019. The religious ceremony, the Aarti, concluding at the Kashi Vishwanath Dham. It's quite interesting, the interplay that the priests are having with the Prime Minister. And what's really interesting is, because you could make out in the screens right behind me, that the Prime Minister chanted
something which is iconic, which is the ethos and the spirit, built into the spirit of Varanasi, which is the chant of Har Har Mahadev. You could hear the Prime Minister say Har Har Mahadev, and there's a way they do it. You know, you put your hands up, you're in obedience to the Lord, and you say Har Har Mahadev. And everyone at the, the Dasha